जटाटवी गलज्जलप्रवाह पावितस्थले महेश्वरस्य नर्तनं प्रचण्डडमरुध्वनि अजयेन भावितं मनो नमामि शङ्करं विभुम् गिरिजासमेतमीश्वरं सदाशिवं त्रिलोचनम् विलोलभालचन्द्रमण्डलप्रभास्फुरत्कपालके प्रज्वलद्गिरीशवक्त्रपङ्कजे दयामृतप्रवाहके अजयस्य चित्तवृत्तिषु प्रकाशमानमीश्वरम् भवानीशं भजे सदा हृदि स्थितं सनातनम् कपालमालिकालसत्कण्ठदेशभूषितम् प्रचण्डताण्डवस्पृहं भुजङ्गराजमण्डितम् अजयस्य नाम साक्षिणं महेश्वरं कृपालयम् नमामि पार्वतीपतिं महोन्नतं परात्परम् शिवेति मन्त्रनादितं जगत्त्रयस्य कारणम् गिरीन्द्रनन्दी प्रियं प्रसन्नवक्त्रपङ्कजम् अजय प्रेरितं स्तवं शृणोतु शम्भुरीश्वरः करोतु मे मनोजयं दिगन्तरस्थितं विभुम् दिगम्बरं त्रिनेत्रिणं कृपाकटाक्षवर्षिणम् उमासमेतमव्ययं महाविभूतिधारिणम् अजयस्य भावसंयुतं स्तवं गृहाण शङ्कर भवभयार्तिनाशनं प्रयच्छ मे शिवं पदम् गिरीशगौर्योरैक्यरूपदिव्यतत्त्वमव्ययम् चिदम्बरं परं पदं प्रपद्ये भक्तवत्सलम्।